శ్రీ మహాలక్ష్మి అష్టకం ఈ అష్టకం భక్తితో ఒక సంధ్యలో పఠించడం వలన పాపాలు నాశనం అవుతాయి రెండు సంధ్యలలో పఠించడం వలన ధనధాన్య సమృద్ధి కలుగుతుంది మూడు సంధ్యలలో పఠించడం వలన శత్రు వినాశనం కలుగుతుందని ఫలశ్రుతి నమస్తే మహామాయే శ్రీ పీఠేసుర పూజితే శంఖ గదాహస్తే మహాలక్ష్మి నమోస్తుతే नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवि महालक्ष्मि नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वधुक्क हरे देवि नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवि महालक्ष्मि नमोऽस्तु ते आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मि नमोऽस्तु ते स्थूलसूक्ष्महारौद्रे महाशक्ते महोदरी महापापहरे देवि महालक्ष्मि नमोऽस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्माता महालक्ष्मी नमोऽस्तु ते श्वेताम्भरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्माता महालक्ष्मी नमोऽस्तु ते महालक्ष्म्याष्टकं स्तोत्रं यः पठेद्भक्तिमान्नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककालं नित्यं महापापविनाशनं द्विकालं यः नित्यं धनधान्यसमन्वितः त्रिकालं यः पटेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्नवरदाशुभा नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मिनमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोस्तुते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुक्कहरे महालक्ष्मी महालक्ष्मि नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मि नमोऽस्तु ते आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मि नमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्ते महोदरी महापापहरे देवी महालक्ष्मि नमोऽस्तु पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्माता महालक्ष्मी नमोऽस्तु ते श्वेताम्भरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्माता महालक्ष्मी नमोऽस्तु ते महालक्ष्म्याष्टकं स्तोत्रं यः पठेद्भक्तिमान्नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककालं पठेन्नित्यं महापापविनाशनं द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पटेन्नित्यं महाशत्रुविनाशनं महालक्ष्मिर्भवीन्नित्यं प्रसन्नवरदाशुभा नमस्ते नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मिनमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवि महालक्ष्मि नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वधुक्क हरे देवि महालक्ष्मि नमोऽस्तु सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मि नमोऽस्तु ते आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मि नमोऽस्तु स्थूलसूक्ष्ममहारौद्रे महाशक्ते महोदरी महापापहरे देवी महालक्ष्मी नमोऽस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्माता महालक्ष्मी नमोऽस्तु ते श्वेताम्भरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्माता महालक्ष्मी नमोऽस्तु ते महालक्ष्म्याष्टकं स्तोत्रं यः पठेद्भक्तिमान्नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककालं पठेन्नित्यं महापापविनाशनं द्विकालं यः पटेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पटेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्नवरदाशुभा नमस्ते महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मि नमोस्तुते ते नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मि नमोस्तुते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुक्कहरे देवि महालक्ष्मी नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मि नमोऽस्तु ते आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मि नमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्ते महोदरी महापापहरे देवी महालक्ष्मि नमोऽस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्माता महालक्ष्मी नमोस्तुते. ते श्वेताम्भरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्माता महालक्ष्मी नमोऽस्तु ते महालक्ष्म्याष्टकं स्तोत्रं यः पठेद्भक्तिमान्नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककालं पठेन्नित्यं महापापविनाशनं द्विकालं यः पटेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पटेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवीन्नित्यं प्रसन्नवरदाशुभा नमस्ते नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मिनमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मि नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वधुक्क देवी महालक्ष्मी महालक्ष्मि नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवि महालक्ष्मि नमोऽस्तु ते आद्यन्तरहिते देवि आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मि नमोऽस्तु ते स्थूलसूक्ष्महारौद्रे महाशक्ते महोदरी महापापहरे देवी महालक्ष्मी नमोऽस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्माता महालक्ष्मी नमोऽस्तु ते श्वेताम्भरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्माता महालक्ष्मी नमोऽस्तु ते महालक्ष्म्याष्टकं स्तोत्रं यः पठेद्भक्तिमान्नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककालं पठेन्नित्यं महापापविनाशनं द्विकालं यः पटेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पटेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्नवरदाशुभा नमस्ते महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मि ते नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुक्क हरे देवि महालक्ष्मि नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मि नमोऽस्तु ते आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मि नमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्ते महोदरी महापापहरे देवी महालक्ष्मि नमोऽस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्माता महालक्ष्मी नमोऽस्तु ते श्वेताम्भरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्माता महालक्ष्मी नमोऽस्तु ते महालक्ष्म्याष्टकं स्तोत्रं यः पठेद्भक्तिमान्नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककालं पठेन्नित्यं महापापविनाशनं द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पटेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवीन्नित्यं प्रसन्नवरदाशुभा नमस्ते नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मिनमोऽस्तु ते नमस्ते गरुडारुढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मि नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वधुक्क देवी देवि महालक्ष्मि नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मि नमोऽस्तु ते आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मि नमोऽस्तु ते स्थूलसूक्ष्महारौद्रे महाशक्ते महोदरी महापापहरे देवी महालक्ष्मी नमोऽस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्माता महालक्ष्मी नमोऽस्तु ते श्वेताम्भरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्माता महालक्ष्मी नमोऽस्तु ते महालक्ष्म्याष्टकं स्तोत्रं यः पठेद्भक्तिमान्नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककालं पठेन्नित्यं महापापविनाशनं द्विकालं यः पटेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पटेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्नवरदाशुभा नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मि नमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयंकरी सर्वपापहरे देवी महालक्ष्मी नमोस्तुते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुक्कहरे देवि महालक्ष्मि नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मि नमोऽस्तु ते आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मि नमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्ते महोदरी महापापहरे देवी महालक्ष्मि नमोऽस्तु पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्माता महालक्ष्मी नमोऽस्तु ते श्वेताम्भरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्माता महालक्ष्मी नमोऽस्तु ते महालक्ष्म्याष्टकं स्तोत्रं यः पटेद्भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककालं पठेन्नित्यं महापापविनाशनं द्विकालं यः पटेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पटेन्नित्यम् महा महा नित्यं महाशत्रुविनाशनम् महालक्ष्मिर्भवी नित्यं प्रसन्नवरदाशुभा नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मिनमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवि महालक्ष्मि नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुक्क हरे देवि महालक्ष्मि नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी योग योग महालक्ष्मी नमोऽस्तु ते आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मि नमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्ति महोदरी महापापहरे देवी महालक्ष्मी नमोऽस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्माता महालक्ष्मी नमोऽस्तु ते श्वेताम्भरधरे देवि नानालङ्कारभूषिते जगस्थिते जगन्माता महालक्ष्मी नमोऽस्तु ते महालक्ष्म्याष्टकं स्तोत्रं यः पठेद्भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककालं पठेन्नित्यं महापापविनाशनं द्विकालं यः पटेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पटेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवीन्नित्यं प्रसन्नवरदाशुभा नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मिनमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करि सर्वपापहरे देवी महालक्ष्मि नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुक्क हरे देवी महालक्ष्मि नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मि नमोऽस्तु ते आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मि नमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्ते महोदरी महापापहरे देवी महालक्ष्मि नमोऽस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्माता महालक्ष्मि नमोस्तुते, ते श्वेताम्भरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्माता महालक्ष्मि नमोऽस्तु ते महालक्ष्म्याष्टकं स्तोत्रं यः पठेद्भक्तिमान्नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककालं पठेन्नित्यं महापापविनाशनं द्विकालं यः पटेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पटेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्य सत्यं शुभा सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मि ते नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मि नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुक्कहरे देवि महालक्ष्मि नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मि नमोऽस्तु ते आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मि नमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्ते महोदरी महापापहरे देवी महालक्ष्मि नमोऽस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्माता महालक्ष्मि नमोस्तुते ते श्वेताम्भरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्माता महालक्ष्मी नमोऽस्तु ते महालक्ष्म्याष्टकं स्तोत्रम् यः पठेद्भक्तिमान्नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककालं पठेन्नित्यं महापापविनाशनं द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पटेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवीन्नित्यं प्रसन्नवरदाशुभा